ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रूं तत्तत्रिया विद्महे योगेश्वराय धीमहि तन्नो
योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ द्रं ह्रीं क्रों दत्तात्रेयाय विद्महे योगेश्वराय धीमहि तन्नो दत्तः प्रचोदयात्। तन्नो दत्तः प्रचोदयात्। तन्नो दत्तः प्रचोदयात्।